श्री शिवपञ्चाक्षरस्तोत्रम्। नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। मंदाकिनी सलिलचन्दनचर्चिताय नंदीश्चर प्रमथनाथ महेश्वराय मंदारपुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वददाब्ज वृन्दसूर्याय दक्षाश्चरनाशकाय श्रीनीलकण्ठ वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्दार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्यापसेवाय दिगंबराय तस्मै यकाराय नमः शिवाय। पंचाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। इति श्रीमच्छंकराचार्य विरचितं शिवपञ्चाक्षरस्तोत्रं सम्पूर्णम्। बिल्वाष्टकं। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्व शिवार्पणम्। त्रिशाखै बिल्वपत्रैश्च यचिन्द्रै कोमलै शुभै शिवपूजां करिष्यामि एकबिल्व शिवार्पणम्। अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुध्यन्ति सर्वपापेभ्यो एकबिल्व शिवार्पणम्। शालग्रामशिलाम् एकां विप्राणां जातु अर्पयेत् सोमयज्ञमहापुण्यम् एकबिल्व शिवार्पणम्। दन्तिकोटिसहस्राणि अश्वमेधशतानि च कोटिकन्यामहादानम् एकबिल्व शिवार्पणम्। लक्ष्म्यास्तनमुत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्व शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्व शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्व शिवार्पणम्। बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकम् अवाप्नुयात्। इति श्रीबिल्वाष्टकं सम्पूर्णम्।